परमेश्वरात् तत्समं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। मंचे विराजमान विदुषः वावन्द्य राजन् महोदयाः मम गुरवः अपि सन्ति। तानपि नमस्कृत्य यथाशक्ति असिद्धवदत्राभात् इति सूत्रम् अधिकृत्य छात्राणाम् अवगतिः यथा स्यात् तथा वक्तुम् इहे। असिद्धवदत्राभात् इदं सूत्रं षष्ठे अध्याये चतुर्थपादे अंगस्य इति अधिकारे वर्तते। 22तमम् इदं सूत्रम् असिद्धवद् अत्र आभात् इति पदच्छेदः त्रिपदं सूत्रम्। सिद्धः नाम निष्पन्नः, न सिद्धः असिद्धः अनिष्पन्नः, असिद्धेन तुल्यं वर्तते इति विग्रहे तेन सहित तुल्ययोगे इति सूत्रेण वतिप्रत्ययः असिद्धवत् इति तद्धितश्च सर्वविभक्तिः इति सूत्रेण अस्य अव्ययत्वम्। अत्र इत्यपि अव्ययं समानाश्रय प्रतिपत्त्यर्थम् अत्र इति शब्दप्रयोगः कृतः। आभात् इति पंचमी विभक्ति एकवचनम्। अत्र आम् अभिविधौ वर्तते। आभात् इति आभं तस्मात् आभात्। आम् मर्यादा वचने इति सूत्रेण पंचमी। आम् मर्यादा विविद्योः इति सूत्रेण अव्ययीभावसमासः। नाव्ययीभावादतोऽन्तो पंचम्याः इत्यनेन पंचम्यां विकल्पेन पंचम्यां नित्यं सुबन्तवद्रूपं भवति। न आभात् इति समास विशिष्टं पदम्। आभम् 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 इति तत्र पंचमे विभक्ते एकवचने आभात् इति भवति। न नास्ति पदद्वयं वा? न एकमेव पदम्। कुतः? इदानीम् आ भात् आकेरलात् इति आकेरलात् आकेरलम् इति प्रयोगः। आकेरलम् आकेरला द्वयमपि आ पृथक् लिखितमस्ति। आकेरलात् तत्तु विवक्षा यतोहि एतत् विभाषा इति अधिकारे नास्ति। विभाषा इति अधिकारे अस्ति। विभाषा मर्यादापि विद्युः ततः पदद्वयम् वक्तुं शक्यते, चिन्ता नास्ति। वाक्यमपि भवति, समासोऽपि भवति। समासस्य स्वीकारे कोऽपि बाधः नास्ति। समासस्वीकारे एकार्थी भावः कल्पनीयः इति द्रव्यं तदेव लागौ एकं पदं भवति। वैयाकरणानां तदेव लागौ एकं पदं भवति। आभाति अविभावसमसो वा? हा एवम् अव्ययीभावसमासः। रूपद्वयं भवति वा? आभम् इति एकं वदतु। तस्य आभम् इति शब्दस्य इदानीम् उपकृष्णात् इति भवति वा न? उभयमपि भवति। यदा उच्यते व्यस्तं चेत् केरलादिति केरलात् इति यदि व्यस्तं तदानीं पदद्वयं मिलित्वा यदि आकेरला उच्यते तदानीम् एकं पदम्। अत्र आभात् इति मिलित्वा वर्तते। मिलित्वा चेत् आकेरलं, भिन्नं चेत् आकेरलात् इत्येव तत् त्रिधापि वक्तुं शक्यते। त्रिधापि वक्तुं शक्यते। आकेरल इति मिलित्वा यदि अस्ति तदानीं पञ्चम्याम् आकेरलात् इति भवति। मिलित्वा आकेरलं स्वीक्रियते। भिन्नतया आकेरलम् इति स्वीक्रियते। न भिन्नता आकेरलम् इति न स्वीक्रियते। तत् न स्वीक्रियते। आकेरलात् इति स्वीक्रियते। तत् स्वीक्रियते। इत्यपि भवति। आकेरलात् इत्यपि भवति। आकेरलम् इत्यपि एवञ्च अस्य सूत्रस्य अर्थः इत्थं फलति। समानाश्रये तस्मिन् कर्तव्ये तदसिद्धं स्यात् इति। अनुदात्तोपदेशमनतितनो इत्यादीनाम् अनुनासिकलोपो झलिक् इत्यादिषु उत्तरसूत्रेषु अस्य सूत्रस्य उपस्थितिः भवति। अनुदात्तान्तानां वनतेश्च लोपः स्यात् झलादु ङिति प्रत्यये परे
सः असिद्धो भवति इति अस्य सूत्रस्य अर्थः इदानीं फलति। उदाहरणं तावत् जङ्गहि इति रूपं। हनधातोः यङ्लुकि लोट्लकार मध्यमपुरुष एकवचनविवक्षायां सिप् प्रत्यये जङ्घन् इति धातुः सिप् प्रत्यये तस्य सेर्यपिच्च इत्यनेन हि आदेशे जङ्घन् हि इति जातम्। अयं हि प्रत्ययः झलादिः वर्तते कित् अपि वर्तते, अतः अनुदात्तोपदेश इत्यादिना नकारस्य लोपः भवति। जङ्घ हि इति जातं जङ्घहि इति रूपम्। अनुदात्तोपदेशः भवति। अनुदात्तोपदेशः उपदेशः अनिति उपदेशः अनुदात्तः एवम् अनिति उपदेशः। इदानीम् अत्र अतो हेः इत्यनेन हेः लुक् कर्तव्यः, अतः पदस्य हेः लुक् स्यात् इति। अतो वदिप्रत्ययः किमर्थः? वदिप्रत्ययः कुत्र असिद्धवदित्यत्र वा? यद्यपि अत्र शत्रुतुपोरसिद्धः इति सूत्रमपि अतिदेशसूत्रम्, इदमपि अतिदेशसूत्रम्। पूर्वत्र सिद्धं तदपि अतिदेशसूत्रमेव। अतः अत्र वदिग्रहणस्य प्रयोजनं नास्ति, स्पष्टप्रतिपत्तये वदिग्रहणं कृतम् इति उक्तमस्ति भाष्ये। एवञ्च प्रकृते जङ्घ हि इत्यवस्थायाम् अतो हेः इत्यनेन हेः लुक् प्राप्तः। लुकि प्राप्ते अत्र नलोपः असिद्धः, अनुदात्तोपदेश इत्यनेन कृतः नलोपः असिद्धः। असिद्धत्वात् अतो हेः इति सूत्रदृष्ट्या अतो हेः इति सूत्रं तु जङ्घन् इति नकारान्तमेव पश्यति कृत्वा हेः लुक् न भवति, जङ्गहि इति रूपम्। अत्र यत्र इदं सूत्रम् उपस्थितं ततः अग्रिमविधिषु यदि एतत् अधिकारसूत्रं प्रवर्तते इति यदि स्वीक्रियते तर्हि शाधि इति रूपं न स्यात्। तथा हि शास अनुशिष्टौ इति धातोः लोट् मध्यमपुरुष एकवचनविवक्षायां शास सिप् शास हि इति स्थिते शाहौ इति एकं सूत्रमस्ति। हि परे शास इत्यस्य शादेशः विहितः, एवं कुचल्भ्यो हेर्धि इत्यनेन धीभावश्च विहितः। तत्र शाहौ इति सूत्रं परे वर्तते, अतः परत्वात् शादेशे कृते इदानीं शाहौ इति सूत्रात् असिद्धवदत्राभात् इति सूत्रम् असिद्धं भवति। एवञ्च शाहौ इति सूत्रात् अग्रे यत् सूत्रं वर्तते तत्र कार्ये कर्तव्ये शाहौ इति शादेशः असिद्धः इति अर्थः स्यात् इति पूर्वपक्षः। अत्र सिद्धान्तः उच्यते एतत्तु अधिकारः द्विधा भवति, शब्दाधिकारः अर्थाधिकारः। शब्दाधिकारस्वीकारे एतदेवं भवति, अत्र अर्थाधिकारः स्वीक्रियते। तत्र अधिदिश्यमानधर्मविरुद्धस्वाश्रयधर्मप्रयुक्तकार्याभावस्य अधिदेशस्तथावसिद्धत्वम् इति स्थानवत्सूत्रे एवम् अत्रापि भवति। अधिदेशः अधिद्धवत्सूत्रम् अधिदेशः अधिद्धत्वम् अधिदिश्यमानो धर्मः अधिद्धत्वेन फलं दत्तम् अधिदिश्यमानधर्मविरुद्धस्वाश्रयो धर्मः अहलं दत्तं तत्प्रयुक्तकार्यं न भविष्यति। शाहौ इति न स्यात्, अतः अधिदेशस्य स्वभावः एवं भवति। तदेनैव सिद्ध्यति किल, किमर्थम् एतादृशप्रयासः? सः विचारः न दृष्टः। इदानीं शास हि इति अस्ति, शा आदेशः भवति वा शास भुजल्पे हेर्धिः इत्यनेन धि आदेशः भवति वा इति विचारः। तत्र परत्वात् शादेशः क्रियते। शादेशे कृते शा हि इति जातम्। इदानीं धीभावः कर्तव्यः। तत्र उक्तम् एवं अपि च आदि इत्यादिसिद्धये चरितार्थम् एवं नारभते तनियमेन नियमस्य प्रकृते विषयो नास्ति। असिद्धवत्सूत्रं तु शाधि इत्यादि सम्पादनार्थं चरितार्थम्। इदानीं शा हि इति स्थिते यत्र शाहौ इति सूत्रं पठितमस्ति ततः अग्रे असिद्धवदत्रावात् इति उपस्थितिः भवति। अयं शब्दाधिकारः।
अतः अत्र अर्थाधिकारे तु यत्र सूत्रे असिद्धवदत्राभादिति पठितं ततः आन्तं षष्ठाध्यायस्य चतुर्थपादस्य अन्तिमसूत्रपर्यन्तमपि अस्य अधिकारः एतत् सूत्रम् उपतिष्ठते अथवा एतत् सूत्रेण यद्बोध्यते अर्थः सः उपतिष्ठते इति इदानीं शादेशे कृते तत्र शादेशस्य असिद्धत्वात् कुजलव्यवहेर्धिः इत्यनेन धीभावे शाधी इति रूपं सिद्ध्यति अपि च अत्र असिद्ध शास्त्रासिद्धत्वं वा कार्यासिद्धत्वं वा इति विचारः कृतः अत्र शास्त्रासिद्धत्वमेव स्वीक्रियते सर्वत्र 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 पूर्वत्र सिद्धम् इत्यत्रापि तथैव यथा पूर्वत्र इत्यत्र एव तथा भवति वा सर्वत्र अत्रापि अत्रापि शास्त्रासिद्धत्वं शादेशः कृते तस्य सिद्धत्वं न उच्यते शादेशे कर्तव्ये एवं शब्दद्वारसिद्धः इत्यत्रापि तत्रापि शब्दद्वारसिद्धः इत्यत्रापि शास्त्रासिद्धत्वं समानाश्रये इति न उच्यते चेत् कः दोषः समानाश्रये इति कथं लभ्यते अत्र इति पदेन लब्धम् अत्र इति पदेन समानाश्रये इति लब्धम् तत्र एवं वदन्ति अत्र इति पदं समानाश्रय प्रतिपत्त्यर्थम् इति अत्र इति पदं नास्ति चेत् इदानीं आश्रयत्वं प्रत्ययेनैव लभ्यते किल आश्रयत्वं प्रत्ययेनैव लभ्यते अत्र इति पदं नास्ति चेत् समान आश्रयत्वं प्रत्ययेन अत्र इति पदं पारिभाषिकं भवति तस्मिन् अस्मिन् इत्यर्थेन पपुषः इति रूपसाधनाय तदेकमेव रूपं न तादृशानि बहूनि रूपाणि भवन्ति पपुष पानेति धातोः परोक्षलिट् इति सूत्रेण लिट्लकारविवक्षायां तस्य कुसुश्च इत्यनेन कुसु आदेशः इदानीम् एकाचोपदेशे एकाचोद्वे प्रथमस्य अजादेर्द्वितीयस्य इति अनुवर्तमाने लिटि धातोरनभ्यासस्य इत्यनेन धातोः द्वित्वे पा वस् इति जातम् इदानीम् अभ्यासकार्ये पा वस् वस्वेकाजाद्घसाम् इत्यनेन इडागमे पा इवस् अयं वसौ प्रत्ययः कित् इति कृत्वा इदानीं यदागमपरिभाषया इडागमसहितस्य प्रत्ययत्वात् आदेश उपदेशे अशीति आतो लोपेट च इत्यनेन पा इति आकारस्य लोपः पपिवस् पपिवान् इति एकवचने रूपं सिद्ध्यति तस्य द्वितीया विभक्ति बहुवचनविवक्षायां पा वस् शस् अस् इत्यवस्थायां इदानीं शस् प्रत्ययं निमित्तीकृत्य वस् इत्यस्य सम्प्रसारणं प्राप्नोति सम्प्रसारणं क्रियते पा उस् सम्प्रसारणाच्च पूर्वरूपम् उस् अस् इति जातम् इदानीम् अयं वस् इति प्रत्ययः अजादिः वर्तते किन्तपि वर्तते अतः आतो लोप इति च इत्यनेन आकारः सम्प्रसारणं चेत् कथम् इडागमः किम् इदानीं पा वस् इति अस्ति खलु वस् अस् इति अस्ति इदानीम् इडागमः न भवति यतोहि अग्रतद्यूहाः पाणिनीयाः इत्यनेन इडागमः यतोहि भविष्यत्काले वलादित्वं नङ्क्षति इति कृत्वा तत्प्रयुक्तं कार्यम् इदानीमेव न क्रियते अतः सम्प्रसारणं तत्र नागेशस्य मते तु एषा परिभाषा नास्ति तत्र प्रतिपदोक्तत्वात् शीघ्रोपस्थितिकत्वात् इति तेन उक्तमस्ति शीघ्रोपस्थितिकत्वात् सम्प्रसारणमेव आदौ भवति अतः पा उस् अस् इत्यवस्थायाम् इदानीम् आदौ लोपेण च इत्यनेन आलोपे पा पु उस् अस् पपुस् शास्त्रसिलहसीनाञ्च इति शब्दे पपुषः इति रूपं सिद्ध्यति पा उस् अस् इत्यवस्थायां
इदानीम् आतो लोप इति च शासिवसि शासिवसि कस्य इदानीम् आतो लोप इति च इत्यनेन पा इति आलोपे कर्तव्ये यत् उस् इति सम्प्रसारणं वर्तते तस्य असिद्धत्वम् असिद्धवदत्रावत् तदेधिकारे एव एतद्वयं सूत्रं वर्तते असिद्धत्वात् इदानीम् आलोपः न प्राप्नोति सम्प्रसारणस्य असिद्धत्वे वस् इति भवति इति चेत् समानाश्रये तस्मिन् कर्तव्ये तदसिद्धम् इति उक्तम् अत्र सम्प्रसारणस्य आश्रयः वर्तते शस् प्रत्ययः आलोपस्य आश्रयः वर्तते उस् इति अजादिप्रत्ययः अतः भिन्नाश्रयत्वात् अत्र कार्यद्वयमपि सम्पत्स्यते पपुषा इति रूपं सिद्ध्यति इति तदनन्तरम् आभात् इति मास्तु असिद्धवत् अस्मात् सूत्रात् भाधिकारपर्यन्तम् अभाधिकारात् यत्किञ्चित् कार्यं विधीयते तत्रापि असिद्धत्वं वक्तव्यम् इति तदानीम् अभाजि इत्यत्र दोषः तथा हि भञ्जो इति धातोः भावकर्म भञ्जो इति धातोः कर्मणि लुङ्लकारे प्रथमपुरुष एकवचनविवक्षायां त प्रत्यये भञ्ज त इत्यवस्थायाम् इदानीं श्लीलुङि इत्यनेन श्ली प्रत्यये अजि इत्यस्यापि अभाजि इति भवति किल भवति किन्तु अत्र प्रसक्तिः नास्ति तस्य धातुः भजसेवायाम् इति उच्यते वा भजधातोः रूपं तु भवति अभाजि किन्तु प्रसक्तस्थले न लोपायाम् अतः भञ्ज अभाजि शागित्युदयं यदा त्वया तदैव अभाजि गोविन्दभवानपि स्थापयति एकत्र भज तः इदानीं श्लीलुङि इत्यनेन श्लीविकरणप्रत्ययः श्लेसिच् इत्यनेन सिचि प्राप्ते चिट् भावकर्मणोः इत्यनेन सिचः स्थाने श्लेः स्थाने चिण् विधीयते भञ्ज चिण् त इदानीं चिणो लुक् इत्यनेन चिणः परस्य त शब्दस्य लुक् लुङ् चूडदात्तः इत्यनेन अडागमः अभञ्ज इति जातम् इदानीं भञ्जेश्च चिणि इति एकं सूत्रमस्ति भञ्जेः नस्य लोपः स्यात् चिणि इत्यनेन नकारस्य विकल्पेन लोपः अभज इति जातम् इदानीम् अत उपधायाः इत्यनेन उपधावृद्धिः क्रियते अभाजि इति रूपं सिद्धम् अभाजि इति रूपं सिद्धम् इदानीम् अत उपधायाः इत्यनेन वृद्धौ कर्तव्यायां भञ्जेश्च चिणि इति नलोपस्य असिद्धत्वे उपधायाम् अकारस्य अभावात् वृद्धिः न स्यात् भञ्जेश्च चिणि इति सूत्रं षष्ठे अध्याये अङ्गस्य अधिकारे चतुर्थे पादे वर्तते असिद्धवदत्रावात् इति अधिकारे वर्तते अत उपधायाः इति तु सप्तमाध्याये द्वितीयपादे वर्तते अतः इदानीम् आभात् इति नास्ति चेत् अत्रापि न लोपः असिद्धः स्यात् असिद्धत्वे उपधावृत्तिः न स्यात् चिन्निमित्तकः न लोपः चिन्निमित्तः न लोपः तर्हि चिन्निमित्तः एव उपधावृत्तिः कथमिति न धातुलोपः न धातुलोपार्थधातुके इति सूत्रं प्रत्याख्यातम् न धातुलोपार्थधातुके इति सूत्रं प्रत्याख्यातम् तस्य तेन साध्यमानस्य रूपस्य कस्यापि आवश्यकता नास्ति अन्यथा साधितम् अन्यथा साधितम् कथम् इग्लक्षणयोः किल एवम् अत्र इग्लक्षणार्थः एवं उपदा अतः एवम् अभाजीति कर्मणि लुङि तत्र भज धातोः अपि भञ्ज धातुरपि रूपं समानं किन्तु अर्थः विद्यते पुनः तत्र विकल्पेन अभञ्जी इत्यपि भवति अभाजी इत्यस्य अभञ्जी इत्यपि भवति रूपसादृश्यमेव अभाजी अतः आभात् इति वक्तव्यम् आभात् इति उच्यते चेत् अत्र उपधावृद्धिः भाधिकारे नास्ति इति नारायणी अभाजिशाखित्युदयं यदा त्वया तदुपरि इदानीम् आभात्
इत्यत्र महाविकायक्षयुगे अभिविदौ आदिदौ अवधिप्रतिपादनार्थम् आपादित आभाति आरभ्य भजिता आदिकालः कियत्पर्यन्तम् इत्यत्र तु यदा प्रत्ययः परश्च इत्यत्र व्याख्यानमेव शरणं तद्वत् तत्रापि व्याख्यानमेव शरणम् इति कृत्वा षष्ठाध्यायस्य चतुर्थपादान्तिमसूत्रपर्यन्तमेव भादिकारः इति आपादितुं आवश्यकम् आभाति आभात् व्याख्यानः एव अनुवर्तितवृत्तिः न तत् सत्यं किन्तु इदानीं आभात् इति नास्ति चेत् प्रकृत उदाहरणेन दोषः भवति खलु अभाजि इत्यत्रैव दोषो नास्ति इदानीम् असिद्धवद् अत्र निवर्तिरस्ति असिद्धवद् अत्र इत्यस्य एवम् एवञ्च आपादिते किमर्थं नावश्यकं दृष्टप्रयोजनं नास्ति इति वक्तव्यं एवम् एवम् किल एवम् राष्ट्रीयकथमस्ति एवं प्रत्याख्यातः प्रत्याख्यातः असिद्धवत् इत्येव सूत्रम् अत्र ग्रहणमपि न आवश्यकम् अत्र ग्रहणमपि न आवश्यकम् अत्र ग्रहणमपि न आवश्यकम् अवश्यकं न इतोपि किञ्चित् इदानीम् आभात् इति अस्ति इति कृत्वा अयं प्रश्नः अत्र अभिविदौ आम् इति न मर्यादायाम् आम् भवतु इति तथा सति इदानीं पुनः शाधि इत्यत्रैव दोषः शास् हि पूर्ववत् भारते इदानीं नावश्यकते निर्णीतं चेत् अयं विचारोऽपि गच्छति तर्हि इदं सूत्रं सः विषयः त्यज्यते समयः व्याख्यानः तत्र इतोपि किञ्चित् किञ्चित् इदं सूत्रं पञ्चनिमेषः इदं सूत्रम् अनित्यं यतोहि तत्र दम्भधातोः लिट्लकार प्रथमपुरुषद्विवचनविवक्षायाम् अतुस् प्रत्यये दम्भ अतुस् इत्यवस्थायां ग्रन्थि श्रन्ति दम्भि खञ्जेन लिटः कित्वं वा इति एकं वार्तिकमस्ति तेन वार्तिकेन विकल्पेन कित्वं विधीयते कित्वम् अस्ति इति पक्षे अनिदितां हलोपदायाः इति इत्यनेन नकारस्य लोपे दम्भ अतुस् नकारो नास्ति दम्भ नाम यद्यपि सः उपदेशे नकार अनुस्वारस्य परसवर्णः इत्यनेन परसवर्णेन मकारः आगतः दम्भ इति इदानीम् अनिदिताम् इति सूत्रदृष्ट्या नकार एव वर्तते संस्कारपञ्चमौ झलितादुषु भुवादेव धातुः इति सूत्रे शब्दरत्ने इयं कारिका वर्तते सम्प्रति न स्मरामि इदानीम् अनिदिताम् इत्यनेन न लोपे दभ अतुस् इत्यवस्थायां धातोः द्वित्वे दभ दभ अतुस् इत्यवस्थायाम् इदानीम् अत एकः मध्ये आदेशादेर् लिङ्निमित्तादेशादिकं न भवति अलङ्गं तदवैव संयुक्तः मध्यस्थस्य अकारस्य एकारस्य अभ्यासरूपश्च इति लिटि इति हेत्वाभ्यासरूपे देभतुः इति रूपं सिद्ध्यते एकः मध्यस्थं दम्भ इति खलु इदानीं नलोपानन्तरम् एवं दम्भ अतुस् इति अस्ति इदानीम् हेत्वाभ्यासरूपं देभतुः इति रूपं सिद्धम् अतः एकः मध्ये इति सूत्रम् एवं अनिदितां हलोपदायः इति इत्यपि सूत्रम् एतत् सूत्रद्वयमपि असिद्धवदत्राभात् इति अधिकारे वर्तते अतः उपदालोप हेत्वाभ्यासलोपे कर्तव्ये उपदालोपः असिद्धः असिद्धत्वे अत्र नकारः वर्तते अतः अत एकल् मध्ये इत्यनेन हेत्वाभ्यासलोपो न भवतः इति चेत् असिद्धवदत्राभात् इति सूत्रेण यत् उच्यते तत् अनित्यम् तस्य अनित्यत्वात् प्रकृते हेत्वाभ्यासलोपो भवतः तौ भवतश्चेत् देभतुः इति रूपं न भवतः चेत् ददम्भतुः इति रूपं तर्हि असिद्धत्वं कथं ज्ञाप्यते इति चेत् सूत्रकारेणैव ज्ञापितं स्नान्दलोपः स्न्यसोर्लोपः इति सूत्रे तपरकरणात् एतत् ज्ञाप्यते तथा हि असधातोः लङ्लकारे प्रथमपुरुषद्विवचनविवक्षायां तस् प्रत्यये तस्य तामादेशे अस् ताम् इत्यवस्थायां इदानीं
श्नसोरल्लोपः स्न्यस्य अस्तेश्च अकारस्य लोपः स्यात् सार्वधातुके ज्ञति इत्यनेन अकारस्य लोपः प्राप्नोति एवं आडजादीनाम् इत्यनेन आडागमश्च प्राप्नोति तत्र परत्वात् श्नसोरल्लोपः इत्यनेन अकारस्य लोपे कृते स ताम् इति जातम् इदानीम् अकारस्य असिद्धत्वात् अयम् अजादिधातुः इति कृत्वा आडजादीनाम् इत्यनेन आडागमे आस्ताम् इति रूपं सिद्धम् इदानीं श्नसोरल्लोपः श्नस्य अस्तेश्च अकारस्य प्रकरणमस्ति आडागमानन्तरम् अल्लोपस्य असिद्धत्वादेव आकारस्य लोपः न भवति एवं सिद्धे तप्रकरणं व्यर्थं तद् व्यर्थीभूय असिद्धवदत्राभात् इति सूत्रस्य अनित्यत्वं ज्ञापयति ज्ञापितायाम् इदानीम् अकारः असिद्धः न भवति चेत् स्नान्तलोपः इति सूत्रे तपरकरणं नास्ति चेत् आडागमानन्तरमपि आकारस्य लोपः स्यात् स्नसोरल्लोपः इत्यनेन आलोपः स्यात् तत् मा भवतु इत्येतदर्थं तपरकरणं चरितार्थम् इति सूत्रकारैः तज्ज्ञाप्यते स्वांशे चारितार्थम् इत्युक्त्वा अवसरं दत्तवन्तः धन्यवादाः आचार्य